सगरेण रक्षां सन्धारयामि। चन्द्रमा मनसो जातः चक्षुर्सूर्यो जायत पुरादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत दूरमस्मश्चत्रवो यन्तदेशाः तदिन्द्राग्नेक्षतां तद्विशाखे तन्नो देवानुमदन्ते पश्चात् पुरस्तात् बहिर्नोऽस्तु राजाधिराजाय कृतज्ञशालिने नमो वयं श्रवणाय कुम्भणे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु श्रेयाय वै श्रवणाय महाराजाय नमः। वायुस्तावन्मग्नोत्रौ मुक्तदेव प्रजापति प्रजया संविधानः प्रमुच्यमाना भुवनश्रेतो गातुं तत्तेजमानाय देवाः कीर्तुं कृण्वन्नकेतवे वेशोमर्या वेशसे समुषद्विरजायताः यज्ञेन युज्यवैदन्तदेवाः कर्माणि प्रमाण्यासन् वेदनागं महिमानस्य दन्ते यत्र पूर्वे साध्या सन्ति देवाः। महावेशमुक्तये नमो नमः। समस्तोपचारपूजां समर्पयामि पाद्यादिवनार्घ्यान् समर्पयामि समस्तोपचारोपचार शुद्धोपचारपूजां समर्पयामि। Anybody अर्चना स्पॉन्सर्ड गणेश अर्चना प्रेताय नमः अग्निगद्भत्सदाय नमः द्रश्रीप्रदाय नमः वाणी प्रदाय नमः अव्ययाय नमः सर्वसिद्धिप्रदाय नमः सर्वत्रयाय नमः सर्वरेप्रियाय नमः सर्वात्मकाय नमः सृष्टिशक्ताय नमः देवाय नमः अनेकाच्युताय नमः शिवाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणे नमः दैमात्रेयाय नमः निस्त्याय नमः भक्त विघ्न विनाशनाय नमः एकदन्ताय नमः चतुर्बाहवे नमः चतुराय नमः शक्तिसंयुताय नमः लंबोदराय नमः सूत्रकर्णाय नमः हरये नमः ब्रह्मदत्तमाय नमः कालाय नमः ग्रहवते नमः कामने नमः सोमे सूर्यामिलोचनाय नमः पाशांकुशधराय नमः चण्डाय नमः गुणातीताय नमः निरंजनाय नमः मकरवशाय नमः संसिद्धाय नमः सिद्धार्चितपदाम्बुजाय नमः बीजपुर फलासक्ताय नमः वरदाय नमः शाश्वताय नमः दीर्घभयाय नमः गजने नमः चक्कने नमः इक्षुचावृते नमः श्रीकाय नमः अजाय नमः उत्तरकराय नमः श्रीपदये नमः स्तुतिहर्षिताय नमः गुणात्रिभेत्रे नमः जटिलाय नमः कलिकल्मषनाशनाय नमः चन्द्रचूडामणे नमः कान्ताय नमः पापहरणे नमः समाहिताय नमः आश्रिताय नमः श्रीकराय नमः सौम्याय नमः भक्तवांछितदायकाय नमः कैवल्यसुखदाय नमः संचिदानन्दविग्रहाय नमः दयायुताय नमः दान्ताय नमः ब्रह्मद्वेषवर्जिताय नमः
ब्रह्मत्य दैत्य भयताय नमः ओम श्रीकंठाय नमः ओम श्रीरमाच्युतानंदे नागराज यज्ञोपवीतकाय नमः ओम स्थूलकंठाय नमः ओम स्वयं कर्त्रे नमः ओम सामे कोशप्रियानो परस्मै ओम कुलकुंडानामग्रन्णे ओम धीराणां वाजीशानां सुविदायकाय नमः ओम लोर्पा बिल्वप्रियाय नमः ओम अव्यक्तमूर्ते नमः ओम अद्भुतमूर्तिवे नमः ओम शैलेन्द्र तनयोत्तुंग केरणोत्तुंग मानसाय नमः ओम स्वलावण्य सुधाधाराय नमः ओम चिदमन्मद विग्रहाय नमः ओम समस्त जगदाधाराय नमः मायने नमः ओम मूषक वाहनाय नमः ओम पुष्टाय नमः ओम पुष्टाय नमः ओम प्रसन्नात्मे नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम श्रीमते संपत् महागणपतये नमो नमः ओम पुष्पं वेदान पुष्पवान् प्रजावान् पुष्पवान् भवने चंद्रमा वाहपां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवते एवं वेदान यो वामायतनं वेदान आयतनवान् भवते अग्निर्वाहपामायतनं आयतनवान् भवते यो वेदायतनं वेदान आयतनवान् भवते आयतनवान् भवति एवं वेदान आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो विष्णुपदायतनं वेदान आयतनवान् भवति आपो वा मुष्यतपदायतनम् आयतनवान् भवति एवं वेदान यो पामायतनं वेदान आयतनवान् भवति चन्द्रमा वा पामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदान आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेदान यो पामायतनं वेदान आयतनवान् भवति नक्षत्राणि वा पामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेदान आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति एवं वेदान यो पामायतनं वेदान आयतनवान् भवति पर्जन्यो वा पामायतनम् आयतनवान् भवति यत्पर्जन्यस्यायतनं वेदान आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेदान यो पामायतनं वेदान आयतनवान् भवति संवत्सरो वा पामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेदान आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेदान यो अप्सुनाभं प्रतिष्ठितां वेदान रथ्येव तिष्ठति राजाय प्रदर्शसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वमूर्ध्वस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदा भावो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरोम् प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदाय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः पुष्पाञ्जलिं समर्पयामि ॐ हरिः ॐ अग्निमीळे पुरोहितं यज्ञस्य देवपुत्रजम् हरिः ॐ शिवेत्वोजेत्वायवस्वपायवस्वदेवोवस्वविदा प्राप्ययदश्रेष्ठतमाय कर्मणे हरिः ॐ अग्नायाहि विषये गृणानो हविलावये
हरिः सन्नो देवी रविश्रयावो भवन्तु वीतये संयोरविश्रवन्तु नः पादोदर्शपूर्णमासो व्याख्यास्यामः प्रातरसमुद्रं भूत्वा अन्यमावहनीयं प्रणीय अग्नेरत्वादि भगवस्योन्नतिं प्रणयति आद्यं प्रथमीशानं पुरुहूतं पुरस्कृतं परमेकाक्षरं ब्रह्मा जगदाव्यक्तं सनातनं स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमहीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षदवर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्तिमद्भो नमः स्वस्तिमन्त्रार्थाश्च सफला सन्दिवन्तः महान्तः अनुगृह्णन्तु श्रीमदसखिलाण्डकोटिब्रह्माण्डनायकस्य सकलजगत् सृष्टिस्थितिसंहार तिरोभवनग्रह कारणीभूतपञ्चकृत्यपरायणस्य अकारोकारमकारात्मक प्रणवाकार श्लोकस्य वल्लभाम्बिका समेत सम्पत्महागणेशस्य अनुष्ठितेऽस्मिन् महाविनायक चतुर्थी पुण्यकाल महाभिषेक महामंगलकर्मणि मध्ये संभावित मंत्रलोपे तंत्रलोपे क्रियालोपे काललोपे नियमलोपे श्रद्धालोपे सत्यविधोक्तविधा शास्त्रानुष्ठितं सांकुशकर्मचित्रं सततं फलतं पूजादिवन्तः महन्तः अनुगृह्णन्तु श्रीमदसखिलाण्डकोटि ब्रह्माण्डनायकस्य वनद जनता विमत वितरण सुरतरूयवण प्रभावस्य श्री वल्लभाम्बिका समेत सम्पत्महागणेशस्य नित्यनुग्रह प्रसादेन अनुष्ठित सर्वेषां भक्तमहाजनानां अस्मिन् दिने कैङ्कर्यपराणां सर्वेषां यजमान्यायजमानानां धनगणगवस्तुवाग्रलक्ष्मीग्राक्षवीक्षिणास्ति सर्वेषां मनोवाञ्छावर्षिश्च पूजासिवन्तः महान्तः अनुगृह्णन्तु विधिवधुवदन सदमकमुपनिखिलसुरवरविभवभरणहरणयन्त्रयन्त्रित स्वान्तसङ्कल्पस्य भूतभविष्यते वर्तमान कालत्रते अवस्तु तत्त्वविषय नित्यनिर्मलजनात्मकस्य मन्त्रपदवर्णभुवन तप्तकलात्मकनद्धमूर्ते सन्दृश्यमाण बिन्दुमध्यवर्ति कृशाणमण्डलसुन्दरमन्दिराभ्यन्तर माणिक्यदेवस्य भक्तजनं तृप्तिफलप्रदान केलीरसिकस्य श्रीशङ्करनारायण परमेश्वरस्य ज्येष्ठकुमारस्य महागणेशस्य नित्यनुग्रह प्रसादेन अस्मिन् दिने अनुष्ठीयमाण महागणेश चतुर्थी पुण्यकाल प्रसादेन सर्वेषां भक्तमहाजनानां जन्मनक्षत्रे जन्मराशिवसात् नामनक्षत्रे नामराशिवसात् अङ्गग्रहवसात् उपग्रहवसात् त्रयकालवसात् कालवसात् कालतः उपद्रववसात् नवांश द्वादशांश त्रिंशांशवसात् ये ये ग्रहाः शुभेतरस्थानेषु स्थिताः तैस्तैः क्रियमाण करिष्यमाण आगामी भावित सूचित वर्तमान तुष्टारिष्टपरिकारद्वारा सततं सर्वेषां भक्तमहाजनानां महाभाल बालिकानां विद्यावानङ्गदत्त सरस्वती ग्राक्ष दक्षिणार्थी अरूढानां कन्यकानां विवाहप्राप्तिः सर्वेषां पुत्रार्थिनां बहुपुत्रावाप्तिः उद्योगार्थिनां उद्योगप्राप्तिः उद्योगसिद्धानां सर्वेषां उद्योगेषु उन्नतपदविवाप्तिः सर्वेषां व्यापारिणां बहुलाभप्राप्तिः सर्वेषां भक्तमहाजनानां क्षेमाभिवृद्धिश्च पूजादिवन्तः महान्तः अनुगृह्णन्तु सर्वे जनाः सुखिनो भवन्तु सर्वं श्रीसम्पत्महागणेशार्पणमस्तु देवदेवोत्तमा देवदासार्वभौम अखिलाण्डकोटि ब्रह्माण्डनायका देवदेवा विनायक चतुर्थी वृद्धकर प्रिया व्रतकथमवधारय। गणेश चतुर्थी स्टोरी विनायक व्रतकल्पम्। ओम गणानां त्वा गणपतिं नमामहे कविं कवीनां उपस्रवस्तमं ज्येष्ठदानं ब्रह्मणां ब्रह्मणस्पदा आनश्वन्योतिविश्वेदसादनं प्रणो देवी सरस्वती भागेभिर्वाजिनीवती धीनापवित्र्यवतु एकदा नैमिषारण्ये रवे सोनकादयः प्रप्रच्युरानतं सर्वे सूतं पौराणिकं खलु। गणेश चतुर्थी is one of the most popular of Hindu festival. This fall on the 4th day after new moon on the Chaturthi day in the Shukla Paksha Bhadrapada period of the month of the Bhadrapada. This function is celebrated over a span of 9 days in our temple. A special abhishekam is performed every day to Lord Ganesha in the morning. This is followed by alankarams, decorations of the God of different styles, including vibhuti, flowers and sandalwood paste. We also perform Mahaganapati Sahasranama Puja, very special events in which the priest chant Thousand's name of the Lord Ganesha Sahasranama Puja every day in the morning. Every day in the evening. So Lord Ganesha is
the removal of obstacles, and hence he is worshipped before starting anything new. On Ganesh Chaturthi day, devotees read a number of stories about Lord Ganesha. Two such stories are given below. Once, Shiva and Parvati had a special fruit, and both the sons Ganesha and Subramanya wanted it. The parents then suggested that the one who circled the world 3 times and comes back first would get it as the prize. Subramanya got on the peacock, his vehicle, his vahana, and flew around that globe in the high speed. Lord Ganesha, on the other hand, is very slow on his vehicle, the mouse. However, he came up with a bright idea that led him to win the prize. He walked around his parents Parvati and Parameshwara 3 times with great devotion. When his parents asked him why he was not circling the world like the Subramanya, he answered that his parents are the whole world for him. He also said that he don't have to go further to travel the whole world. Subramanya, on returning back, learned of this and accepted his defeat and bowed to his brother Lord Ganesha. Another story of Lord Ganesha is the one that leads devotees to the story of Samantaka jewel, which is quoted in Srimad Bhagavatam, the story describing the life of Lord Krishna. Once, in a moment of embarrassment, the moon in the sky had a laugh at Lord Ganesha and drew a curse from him. When moon realized his mistake, Ganesha withdrew his curse. However, not completely. He made it known that seeing the moon on his birthday, 4th day after new moon, is inauspicious. The bad effects came. However, be nullified if one listened to the story of Samantaka jewel. Once Satrajit, a nobleman of Dwarka, had a jewel called Samantaka, gifted to him by the sun god. This gem could produce every day, could produce 8 meters of gold every day to its owner. He gave this precious stone to his brother Prasena. The mysterious absence of Prasena made Satrajit suspect Lord Krishna to have played to a foul play. Lord Krishna had not done anything wrong. So Lord Krishna took all special efforts to trace the truth behind the missing Prasena. He found the corpse of Prasena. There were footprints of a lion nearby. Following these footprints, Lord Krishna entered the cave of Jambavanta. He fought with Jambavanta for 28 days. At last, Jambavanta understood that Sri Krishna was Sri Rama himself, handed over Samantaka jewel to him. Lord Krishna gave the gem to Satrajit and thus put
put an end to all the accusations against him. Lord Krishna was surprised at all the things that had happened. He was told by the great sages that the whole thing was because he saw the moon on the fourth day after new moon and Lord Ganesha's curse on the moon. Lord Krishna then worshipped Lord Ganesha. The devotees believed that those who see the moon on this day will not suffer if they listen to the story of Shemantaka Juyar. May the blessing of Lord Sri Venkateshwara and Sri Mahaganapati, Sri Mahalakshmi and Sri Mahaganapati be with you and your family. HTCS. जय बोलिए गणेश महाराज की। स्वस्ति प्रियां प्रतिपालयन्ता न्यायेन मार्गेण महिमैषाः ओ ब्राह्मणे विश्वोत्तरं लोकान्तरं सुखमोऽन्तु कालेन प्रतिपालयन्तानि देवयच्छोभयतो ब्राह्मणाः प्रदक्षिण तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिपा समर्पयामि मज्ञानाद्भृते भ्रान्त्याय न्यूनमधिकं कृतं तत्सर्वं क्षमितां देव प्रसीद गणनायक क्षमा प्रार्थना समस्तोपचार भक्तोपचारपूजां समर्पयामि सर्वेषां समस्तमहागणेशप्रसाद फलसिद्धिरस्तु सत्यास्तु जगन्मानस्य कामः एतदधर्मसिनो गीते सब्रह्म पूजाय कल्पते सर्वतः सुखमेधते सर्वविघ्नैर्न बाध्यते सपञ्चमहापातकोपपातकानात्मपद्यते सामधीयानन्दं पापं नाशयति आपदीयानन्दं पापं नाशयति सायं प्राणप्रज्ञानः पापो पापो भवति धर्मार्थकाम्यं मोक्षं च सिद्धति धर्मधर्मशास्त्रमधिष्ठाय न देयति मोहादास्तनि समापियान् भवति सहस्रावस्तनातिर्यं आयुष्मान भवा ऐश्वर्य सतमानं भवति ओम गणानां त्वा गणपतिं हवामहे सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अवक्ता
अवतारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोजारमवशिष्यम् अवपश्चात्तादो अवपुरस्तादो अवोत्तरात्तादो अवचोर्धात्तादो अवाधनात्तादो सर्वतो मां पाहि पाहि वाङ्मयस्मृतिमयः ज्ञानमयो ज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं मयोऽयमेष्यति सर्वं जगदिदं मयप्रत्येति त्वं भूमिरापो निलो नभः त्वं चत्वारिमां परिमितापदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे नित्यो सत्यत्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् कृष्णो वायुष्णो सूर्यस्त्वं चन्द्रमार्गं भगवद्भवस्वयं अकारो मध्यमरूपो अनुस्मारस्यान्त्यरूपो लिङ्गरुत्तररूपो नादस्सन्धानो संविदा सन्धिः वैशाखानेसि विद्या जनकरतिः गायत्री चन्द्रः महागणपतिर्देवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय प्रचोदयात् एकदन्तं चक्रहस्तं पाशमङ्कुशम् अभयं वरदं भक्तयोद्धानं पुष्पध्वजं भक्तं लम्बोदरं संस्कृतमापुसमो भक्तामितं चिरञ्जीवं जगत्कारणमस्कृतम् आगतभूतं च सत्यादोषेः पुरुषार्थम् एवं जायन्ति यो नित्यं सयो जीवविनाम्बरः ॐ नमो व्रातपतये नमो गणपतये नमः प्रणपतये नमस्ते एकदन्ताय विघ्नविनाशने स्फुटाय श्रीवरदमूर्तये नमो नमः एतदधर्मशिरो यो जीविते ब्रह्मभूयाय कल्पते सर्वपशुपमेधते सर्वविघ्नैर्नबाध्यते सपञ्चमहापातकोपपातकात्मच्यते सायनदीयानो पापं नाशिते प्रातःदीयानो रात्रिकं पापं नाशिते सायन्त्रात्मज्ञानपापो पापो भवति धर्मार्थकाम्यमोक्षं च गच्छति धर्मशीर्षमधिष्ठाय वेदो यो निर्मोहाद्दास्यति उपादीयान् भवति सहस्रान्तामधीते पवनेन साधयेदो अनेन गणपतिमभिषिञ्चति समाग्मे भवति कुक्षां तस्मिन् जगत्सविद्यावान् भवति विद्यभर्मणभाग्यं ब्रह्माद्यागं विद्यां विवेति कदाचिनेति यो दूर्वाङ्कुरैर्नित्यवैश्रवणोपो भवति यो राजैर्नित्यसैशोभान् मेधावान् भवति यो मोदकसहस्रेण यजति तदाञ्चलबलमाप्नोति सर्वं लभते सर्वं लभते अष्टो ब्राह्मणान् संलेखनाः सूर्यलक्षस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासंभवायत्रासमन्त्रो भवति महारुद्रामुच्यते महारुद्रामुच्यते महापामुच्यते सर्वविद्धमति एवं वेद इत्युपनिषदो ॐ भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षभद्रचित्राः वीरङ्गैः स्पृष्टुमाकुशस्तनूभिः वसेम देवैः तञ्जरायुः स्वस्य न इन्द्रो वृद्धश्रवाः स्वस्य नः पूषा विश्ववेदाः स्वस्य हस्ताक्षो अरिष्टनेमिः स्वस्य नो बृहस्पतिर्दधातु ॐ शान्तिः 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 हरिः ॐ तत्सतु सर्वसिद्धिप्रदः सर्वतयः सर्वनीभ्यः
Finish.